श्री आदित्य स्तोत्रम् श्री गणेशाय नमः। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। ॐ आदित्य सविता सूर्यः पूषार्गशीघ्रगो रविः भगस्तष्टवार्यमाहंसो हेलिस्तेजो निधिर्हरिः। दीननाथो दिनकरः सप्तशक्तिः प्रभाकरः विभावशुर्वेदकर्ता वेदांगो वेदवाहनः। हरिदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः। भूयाश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः। ध्वान्ते बसिंहः सर्वात्मा लोकनेत्रो विकर्तनः। मार्तण्डो मिहरः सूरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः। सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः। धन्वन्तरिर्व्याधिहर्ता दुद्रुकुष्ठविनाशनः। चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः। दुःखशोकापहर्ता च कमलाकर आत्मभुः। नारायणो महादेवो रुद्रः पुरुष ईश्वरः। जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः। इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः। श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः। शरीर्विदुन्तुदः केतु कालः कालात्मको विभुः। सर्वदेवमयो देवः कृष्णः कामप्रदायकः। य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम्। सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः। पुत्रवान् श्रीमान् जायते सन संशयः। रविवारे पठेद्यस्तु नामान्येतानि भास्वतः। पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः। सद्यः सुगमवाप्नोति चायुर्दीर्घं च नीरुजम्। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। ॐ आदित्य सविता सूर्यः पूषार्गशीघ्रगो रविः भगस्तष्टवार्यमाहंसो हेलिस्तेजो निधिर्हरिः। दीननाथो दिनकरः सप्तशक्तिः प्रभाकरः विभावशुर्वेदकर्ता वेदांगो वेदवाहनः। हरिदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः। भूयाश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः। ध्वान्ते बसिंहः सर्वात्मा लोकनेत्रो विकर्तनः। मार्तण्डो मिहरः सूरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः। सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः। धन्वन्तरिर्व्याधिहर्ता दुद्रुकुष्ठविनाशनः। चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः। दुःखशोकापहर्ता च कमलाकर आत्मभुः। नारायणो महादेवो रुद्रः पुरुष ईश्वरः। जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः। इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः। श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः। शरीर्विदुन्तुदः केतु कालः कालात्मको विभुः। सर्वदेवमयो देवः कृष्णः कामप्रदायकः।
य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः ॐ आदित्य सविता सूर्यः पूषार्गशीघ्रगो रविः भगस्तष्टवार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तशक्तिः प्रभाकरः विभावशुर्वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूयाश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्ते बसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दुद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः शरीर्विदुन्तुदः केतु कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः ॐ आदित्य सविता सूर्यः पूषार्गशीघ्रगो रविः भगस्तष्टवार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तशक्तिः प्रभाकरः विभावशुर्वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूयाश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्ते बसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दुद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः
जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतु कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान्धनवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः ॐ आदित्य सविता सूर्यः पूषार्गशीघ्रगो रविः भगस्तष्टवार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तशक्तिः प्रभाकरः विभावशुर्वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूयाश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्ते बसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डोमिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दुद्रो कुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः सौरिर्विदुन्तुदः केतु कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान्धनवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः ॐ आदित्य सविता सूर्यः पूषार्गशीघ्रगो रविः भगस्तष्टवार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तशक्तिः प्रभाकरः विभावशुर्वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूयाश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्ते बसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डोमिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः
विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दुद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः शरीर्विदुन्तुदः केतु कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान्धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः ॐ आदित्य सविता सूर्यः पूषार्गशीघ्रगो रविः भगस्तष्टवार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तशक्तिः प्रभाकरः विभावशुर्वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूयाश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्ते बसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दुद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः शरीर्विदुन्तुदः केतु कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान्धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः ॐ आदित्य सविता सूर्यः पूषार्गशीघ्रगो रविः भगस्तष्टवार्यमाहंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तशक्तिः प्रभाकरः विभावशुर्वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूयाश्रियो गृहपतिः सर्वलोकनमस्कृतः
जपा कुसुम शङ्काशो भाष्वा नदिति नन्दनः ध्वान्ते बसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दुद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः शरीर्विदुन्तुदः केतु कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान्धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुगमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः ॐ आदित्य सविता सूर्यः पूषार्गशीघ्रगो रविः भगस्तष्टवार्यमा हंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तशक्तिः प्रभाकरः विभावशुर्वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनीबोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूयाश्रियो गृहपतिः सर्वलोकनमस्कृतः जपा कुसुम शङ्काशो भाष्वा नदिति नन्दनः ध्वान्ते बसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी सनश्चर्पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दुद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः शरीर्विदुन्तुदः केतु कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान्धनवान् श्रीमान् जायते सन संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुगमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः ॐ आदित्य सविता सूर्यः पूषार्गशीघ्रगो रविः भगस्तष्टवार्यमा हंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तशक्तिः प्रभाकरः विभावशुर्वेदकर्ता वेदांगो वेदवाहनः
हरिदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूयाश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्ते बसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दुद्रो कुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः शरीर्विदुन्तुदः केतु कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडानाशाय राजेन्द्र नामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः ॐ आदित्य सविता सूर्यः पूषार्गशीघ्रगो रविः भगस्तष्टवार्यमा हंसो हेलिस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तशक्तिः प्रभाकरः विभावशुर्वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूयाश्रियो गृहपतिः सर्वलोकनमस्कृतः जपाकुसुमशङ्काशो भास्वानदिति नन्दनः ध्वान्ते बसिंहः सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहरः सूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्चरपिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दुद्रो कुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभुः नारायणो महादेवो रुद्रः पुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीद ईशान इन्दुश्च भौमः सौम्यो गुरुः कविः शरीर्विदुन्तुदः केतु कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतर्नामभिर्मृत्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् एते श्री भविष्यपुराणे आदित्यस्तोत्रम्
श्री सूर्यार्पणमस्तु। ओम श्री सूर्यदेवाय नमः।